अव्यक्तं व्यक्तिमापन्नम् अव्यक्तं व्यक्तिमापन्नम् अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः मन्यन्ते मामबुद्धयः मन्यन्ते मामबुद्धयः परं भावमजानन्तः परं भावमजानन्तः परं भावमजानन्तः ममाव्ययमनुत्तमम् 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 अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम् परं भावमजानन्तः ममाव्ययमनुत्तमम् परं भावमजानन्तः ममाव्ययमनुत्तमम् अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम् अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम् अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम्।